विशतां देवीं सर्वकामांश्च देहि मे पुत्रपौत्रधनं धान्यं हस्त्यश्वादिगतिरसं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते वैनतेयसोमं पिबसोमं पिबतु वृत्रः सोमं धनस्य सोमिनो मह्यं ददातु सोमिनी न क्रोधो न समात्सर्यं न लोभो नाशुभावतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा वर्षन्तु ते दिवाकरिदिवो अभ्रस्य विद्युताः रोहन्तु सर्वबीजान्यपब्रह्म द्विषोजहि पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व या सा पद्मासनस्था विपुलकटितटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभर्णमिता शुभ्रवस्त्रोत्तरीया लक्ष्मीर्दिव्ये गजेन्द्रैर्मणिगणखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता वसतु मम गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्र राजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्द